அருள வேண்டும் தாயே, எனக்கருள வேண்டும் தாயே, எனக்கருள வேண்டும் தாயே. அங்கையர் கண்ணி நீயே, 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 எனக்கருள வேண்டும் தாயே. பொருளும் புகழும் பொருந்தி வாழ, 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 புவியில் நான் தலை சிறந்து வாழ, பொருளும் புகழும் பொருந்தி வாழ, புவியில் நான் தலை சிறந்து வாழ அருள வேண்டும் தாயே. அங்கையர் கண்ணி நீயே, எனக்கருள வேண்டும் தாயே. கலைகள் கற்கவும் கற்பனை செய்யவும் காலம் கடவாமல் கருத்தை திருத்தவும், கலைகள் கற்கவும் கற்பனை செய்யவும் காலம் கடவாமல் கருத்தை திருத்தவும், கலைகள் கற்கவும் கற்பனை செய்யவும் காலம் கடவாமல் கருத்தை திருத்தவும், உலகிலே நல்ல உண்மைகள் பேசவும், உலகிலே நல்ல உண்மைகள் பேசவும், உலகிலே நல்ல உண்மைகள் பேசவும், உலகிலே நல்ல सखयमाशिरा दम्पती वामवश्रुतः। पुमान् पुत्रो जायते विन्दते वस्वथ विश्वे अरपा एधते गृहः। आशीर्भाजा दम्पती वाममश्नुतामरिष्ठो राजः स च तागुं सपोचसा। यासि चत्सन्दुद्धम् कुम्भ्यासहेष्टेन या मन्दमतिम् जहातु सः। सर्पिर्ग्रीवी पीवर्यस्य जाया पीवानः पुत्रा अकृशासो अस्य। सहजा निर्यः सुमखस्य पानजिन्द्राजाशिरकम् सह कुम्भ्यादात्। आशीर्म ऊर्जमुत सुप्रजास्त्वमिषम् दधातु द्रविणगुम् सवर्चसम्। सञ्जयन् क्षेत्राणि सहसाहमिन्द्रकृण्वानो अन्यागुम् अधरान् सपत्नान्। आशिषमेवैतामाशास्ते पूर्णपात्रे अन्ततो दुष्टुभा चतुष्पद्वा एतच्छन्दः प्रतिष्ठितम् पत्न्यै पूर्णपात्रे भवति। अस्मिन् लोके प्रतितिष्ठानीति अस्मिन्नेव लोके प्रतितिष्ठति। अथो वाग्वा अनुष्टुक् वाङ्मिथुनम् आपो रेतः प्रजननम्। एतस्मात्ते मिथुनाद्विद्योतमानस्तनयम् वर्षति। रेतः सिञ्चन् प्रजाः प्रजनयन् यद्वै यज्ञस्य ब्रह्मणा युज्यते। ब्रह्मणा वै तस्य विमोकः। अद्भिः शान्तिः विमुक्तम् वा एतर्हि योक्तम् ब्रह्मणा। आदायै तत्पत्नी सहाप उपगृह्णीते शान्त्यै। अञ्जलौ पूर्णपात्रमानयति। प्रेतदेवास्याम् प्रजाम् दधाति। प्रजया हि मनुष्यः पूर्णः। मुखम् विमृष्टे अवभृथस्यैव रूपम् कृत्वोत्तिष्ठति। गोमृगकण्ठेन प्रथमाहुतिम् जुहोति। पशवो वै गोमृगः। रुद्रो अग्निस्पृष्टकृत्। रुद्रादेव पशूनन्तर्दधाति। अथो यत्रैषाहुतिर्भूयते न तत्र रुद्रः पशूनभिमन्यते। अश्वसफेन द्वितीयामाहुतिम् जुहोति। पशवो वा एकशफम्। रुद्रो अग्निस्पृष्टकृत्। रुद्रादेव पशूनन्तर्दधाति। अथो यत्रैषाहुतिर्भूयते न तत्र रुद्रः पशूनभिमन्यते। अयस्मजेन कमण्डलुना तृतीया आहुतिम् जुहोत्यायास्यो वै प्रजाः। रुद्रो अग्निस्पृष्टकृत्। रुद्रादेव प्रजा अन्तर्दधाति। अथो यत्रैषाहुतिर्भूयते न तत्र रुद्रः प्रजा अभिमन्यते। अपश्यम् वामनसा चेकितानम् तपसो जातम् तपसो विभूतम्। इह प्रजामिह रयिगुं रराणः प्रजायस्व प्रजया पुत्रकामा। अपश्यम् वामनसा दीध्यानागस्वायान्तनोगम् वृत्तियेनाथमानाम्। उपमामुच्चायुवतिर्बभूयाः प्रजायस्व प्रजया पुत्रकामे। आयुष्मन्तम् वत्यस्वन्तम् अथो अधिपतिम् विशाम्। अस्याः पृथिव्या अध्यक्षम् इममिन्द्रवृषभम् कृणु। ओष्णः पाशेन मह्यम् दीर्घायुत्वाय। शतरूपाय शतशारदाय शतकं शरद्भ्य आयुषे वर्चसे जीवात्मै पुण्याय एतेन वै देवा जयित्वानि जित्वा यं काममकामयन्त तमाप्नुवन् यं कामं कामयते तमेतेनाप्नोति। पृथ्वी सुवर्चा युवतिः सजोषाः पौर्णमास्युदगाच्छोभमाना आभ्यायजन्ते दुरितानि विश्वा पुरन्दुहाञ्यजमानाय यज्ञम् रथ्यास्महव्यैर्नमसोपसद्य मित्रम् देवम् मित्रधेयम् नो अस्तु। अनुराधान् हविषा बद्धजन्तः शतम् जीवेम शरदः सवीराः क्षत्रस्य राजा वरुणाधिराजः नक्षत्राणागुं शतभिषग्वसिष्ठः तौ देवेभ्यः कृणुतो दीर्घमायुः। नवो नवो भवति जायमानोऽह्नाङ्केतुरुषसामेत्यग्रे भागम् देवेभ्यो विदधात्याजन् प्रचन्द्रमास्तिरति दीर्घमायुः। पर्यात्या अनन्तराजाय सर्वस्तोमोदिरात्र उत्तममहद्भवति सर्वस्यात्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वम् जयति। शतमानम् भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति। सन्तासिञ्चाभिजजुषा प्रजामाजुर्धनम् च सुमङ्गलीरियम् वधूरिमागम् समेत पश्यत सौभाग्यमस्यै दत्तायाथास्तं विपरेतन। इमाम् त्वमिन्द्रमेढ्वः सुपुत्रागुम् सुभगाम् कुरु दशास्याम् पुत्रानाधेहि पतिमेकादशम् कृधि। उभावामिन्द्राग्नी आहुमध्या उभाराधसः सह मादयध्यै उभादातारा विशाखम् रजेटामुभावाजस्य सातये हुवेवाम् अश्रभगुं हि भूरिदावत्तरा वाम् विजामातुरुतमाघास्यादात् अथा सोमश्च प्रयते युवभ्यामिन्द्राग्ने स्तोमम् जनया विनव्यम् इन्द्राग्नेन मतिम् पुरो दासपत्नीरधोनुतम् साकमेकेन कर्मणा शुचिन्दुस्तोमन्दवजातमद्येन्द्राग्ने वृत्रहणा जुषेथाम् उभाहि वागम् सुहवाजो हवीभिता वाजकम् सद्य उशते धेष्ठा वयमुत्तापथस्पते रथम् न वाजसातये धिये पूषम् न युज्महि पथस्पथः परिपतिम् वचश्चाकामेन कृतो अभ्यारढर्कम् स नो रासश्चुरुधश्चन्द्राग्राधियम् धियगुम् शेषधाधिप्रपोषा क्षेत्रस्य पतिना भजगम् हितेनेव जयामसि। रामश्चम् वासयित्रा स नो वृणातीदृशे क्षेत्रस्य पते मधुमन्दमोर्विन्धेनुरिभपयो अस्मासु धुक्ष्वा मधुश्च्युतम् घृतमिव सुपोतव्रतस्य नः पतयो मृडयन्तु। अग्ने नय सुपथा राजे अस्मान् विश्वानि देव भजुनानि विद्वान् युजोऽध्यस्त्वज्जुहुराणमे नो भोजिष्ठाम् ते नम उक्तिम् विधेम। आदेवानामपि पन्थामगन्मयच्छक्रवामतदनुप्रवोढुम् अग्निर्विद्वान् स्वयजात्सेदुहोतासो अध्वरान् स ऋतून् कल्पयाति। यद्वाहिष्ठम् दधग्रजे बृहदच्च विभावसो। महिषीवत्वद्रयस्तद्वाजा उदीरते। अग्ने त्वं पारजानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा। ओश्च पृथ्वी बहुला न उर्वी भवतोकायतनयाय संयोः। त्वमग्ने प्रतपा असि देव आमत्येष्वा त्वं यज्ञेष्वीड्यः। यद्वा वयं प्रविनाम व्रतानि विदुषां देवा अविदुष्टरासः। अग्निष्टद्विश्वमापृणाति विद्वान् येभिर्देवागुं ऋतुभिः कल्पयाति। अग्ने तेजस्विन् तेजस्वी त्वं देवेश भूयास्तेजस्वन्तं मामाजुष्वन्तं वच्चस्वन्तं मनुष्येषु कुरुधीत्यादिचत्वा तपसश्च तेजसे जुहोमि तेजो विदसि तेजो मामाहासीन्माहं तेजोहासिषं मामां तेजोहासीदिन्द्रोजस्विन्दोजस्वी त्वं देवेषु भूया ओजस्वन्तं वामाजस्वन्तं वच्चस्वन्तं मनुष्येषु गुरु ब्रह्मणश्चत्वा क्षत्तस्य चौजसे जुहोम्योजो विदस्योजो मामाहासीन्माहमोजोहासिषं वामामोजोहासीत्। सूर्यभ्राजस्मिन् राजस्ते त्वं देवेषु भूयाभ्राजस्वन्तं वामाजस्वन्तं वच्चस्वन्तं मनुष्येषु कुरु वायोश्चत्वा पाञ्चभ्राजसे जुहोमि सुवर्विदसि सुवर्मामाहासेन्माहगं सुवर्हासिषं मामागं सुवर्हासेन्मयि मेधां मयि प्रजां मयि यक्तिस्तेजो दधातु मयि मेधां मयि प्रजां मयीन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु। जीवोतस्यैव भवति प्रतीकं यद्वर्मे याति सपदामुपस्थे। अनाविद्धया तनुवाचयत्वगुं सत्त्वा वर्मणो महिमा पिपर्तु। धन्वनागा धन्वनाजिं जयेम धन्वना देव्राः सपदो जयेम। धनुश्चक्रारपकामं कृणोति धन्वना सर्वाः प्रदिशो जयेम। वक्ष्यन्ते वेदागनेगन्ति कर्णं प्रियगं सखायं वरिषस्वजाना। योषेव शिङ्क्ते वितताधिधन्वन्त्या इयगुं समने पारयन्ति। ते आचरन्ति समने वयोषा मातेव पुत्रं बिभ्रतामुपस्थे। अपशत्रून् विद्यतागुं संविधाने आर्ति इमे विस्फुरन्ति अमित्रान्। बह्वीनां पिता बहुरस्य पुत्रश्चिश्चा कृणोति सपना भगत्य। इषुभिः सङ्काः पृतनाश्च सर्वाः पृष्ठे निनद्धो जयति प्रसूतः। रथे तिष्ठन् नयति वाजिनः पुरो यत्र यत्र कामयते सुषारथिः। अभीशूनां महिमानं वनायत वनः पश्चादनुयच्छन्ति रश्मयः। तीव्रान् घोषान् कृण्वते वृषपाणयोस्तारथेभिः सह वाजयन्तः। अवक्रामन्तः प्रपदैरमित्रान् क्षिणन्ति शत्रूगुं गणपव्ययन्तः। रथवाहनगं हविनश्च नाम यत्रायुधं निहितमस्य वर्म। तत्र रथमुपशक्मगं सदेव विश्वाः भयगं सुवनश्च मानाः। स्वादुषगं सतः पितरवयोधाः कृच्छ्रेश्रितः शक्तिमन्दो गभीराः। चित्रसेना इषुबला अवृद्धाः सतो वीरा पुरवो अभ्रातसाहाः। ब्राह्मणासः पितरः सोम्यादश्चिवेनोऽद्या वा पृथिवी अनेहसा। पूषा नः पातु दुरितादृता वृधो रक्षा मा किं नो अघशकं सनीषत। सुपर्णं वस्ते मृगो अस्यादन्तो गोभिः सन्नद्धा पतति प्रसूता। यत्रा नरः सञ्च विचक्रवन्ति तत्रास्मभ्यमिषभश्चन्वयगुंसन्। रुचिते परिवृन्धिनोष्मा भवतु नस्तनूः। सोमो अधिब्रवीतु नोदितिः शर्म यच्छतु। आजङ्घन्ति सान्वेषाम् जघनागुम् उपजिघ्नते। अश्वादधिप्रचेतसोऽश्वान् समत्सु चोदय। अहिरिव भोगैः परिणेति बाहुन्याजाहेतिम् परिबाधमानः। हस्तघ्नो विश्वाभजुलानि विद्वान् पुमान् पुमागुम् सम्परिपातु विश्वतः। वनस्पते वेद्यङ्गो हि भूया अस्मत्सखा प्रतरणः सुवीरः। गोभिः सन्नद्धो असि वीडयस्वास्थाता ते जयतु जेत्वानि। दिवः पृथिव्याः पर्योजमुद्भृतम् वनस्पतिभ्यः पर्याभृतगुम् सहः। अपामोज्मानम् परिगोभिरावृतमिन्द्रस्य वज्रगम् हविषा रथंयज। इन्द्रस्य वज्रो मरुतापनीकम् मित्रस्य गर्भो वरुणस्य नाभिः। सेमान्नो हव्यदातिञ्जुषाणो देवरथः प्रतिहव्या गृभाय। उपश्वासय पृथिवीमुतज्जाम् वरुत्रा ते मनुताम् विष्ठितम् जगत्। सुदुन्दुभे सजोरिन्द्रेण देवैर्दूराद्दवीयो अपसेधशत्रून्। आक्रन्दजपनमोजो न आधानिष्टनिः दुरिता बाधमानः। अपप्रोथदुन्दुभे दुच्छुनागम् जित इन्द्रस्य भुष्टिरतिवीटजस्त्वा। आमोरज प्रत्यावर्तदेवा केतुमद्दुन्दुभिर्वावदीति। समस्तबन्धास्तरन्ति नो नरोऽस्माकमिन्द्ररथिनो जयन्तु। देवसुवामेतानि हवीगुंसि भवन्ति। एतावन्तो वै देवानागुं सवाः। तदेवास्मै सवान् प्रयच्छन्ति। तयेनगुं सुवन्ते। अग्निरेवैनं ग्रहपतीनागुं सुवते। सोमो वनस्पतीनाम् रुद्रः पशूनाम् बृहस्पतिर्वाचाम् इन्द्रो ज्येष्ठानाम् मित्रः सत्यानाम् वरुणो धर्मपतीनाम् एतदेव सर्वम् भवति। सविता प्रसवानागम् सुवतामिति हस्तम् गृह्णाति प्रसूत्यै। ये देवा देवसुवस्थेत्याह यथा यजुरेवैतत्। महते क्षत्राय महत आधिपत्याय महते जानराज्यायेत्याह। आशिषमेवैतामाशास्ते। एषवो भरता राजा सोमोऽस्माकम् ब्राह्मणानाकम् राजेत्याह। तस्मात् सोमराजानो ब्राह्मणाः प्रतित्यन्नाम राज्यपधायेत्याह। राज्यमेवास्मिन् प्रतिदधाति। स्वाम् तनुवम् वरुणो अशिश्रेदित्याह। वरुणसममेवावरुन्धे। शुचेर्मित्रस्य प्रत्या अभूमेत्याह। शुचिमेवैनम् प्रत्यम् करोति। अमन्महि महत ऋतस्य नामेत्याह। वरुत एवैनम् सर्वे प्राता वरुणस्याभूवन्नित्याह। सर्वव्रातमेवैनम् करोति। विभित्त एवैररातिमतारीदित्याह। अरातिमेवैनम् धारयति। असोषुदन्तयज्ञिजा ऋतेनेत्याह सदयत्येवैनम् व्यधृतो जनिमानन्न आनडित्याह आयुरेवास्मिन् दधाति ताभ्याम् विमृष्टे विपाद्यजमानः प्रतिष्ठित्यै अग्निशोमीयश्चैकादशकपालश्च देवसुमाम् च हविषा भक्तये स्पृष्टकृते समपद्यति देवताभिदेवैनमुभजतः परिगृह्णाति विष्णुक्रमान् क्रमते विष्णुरेव भूत्वेमान् लोकानभिजयति। अङ्गिरसो वै सत्रमासत तेषाम् वृष्टिर्घर्मदुकासीत् सज्जीषेणाजीवत् ते ब्रुवन् कस्मै नु सत्रमास्महे हे स्या ओषधेर्न जनयाम इति ते दिवो वृष्टिमसृजन्त यावन्तस्तोका अवापद्यन्त तावतीरोषधयो जायन्त राजाताः पितरो विषेणालिम्बन् तासा अञ्जग्ध्वारुप्यन्त्यैत् हे ब्रुवन् क इदमित्थमकरिति वयम् भागधेयमिच्छमाना इति पितरो ब्रुवन् किं वो भागधेयमिति अग्निहोत्रजेवनोऽप्यस्त्वित्यब्रुवन् तेभ्य एतद्भागधेयम् प्रायच्छन् यद्धुत्वा निवार्ष्टि ततो वैद ओषधीरस्वदयन् यदेवम् वेद स्वदन्ते स्मा ओषधयः ते वत्समुपावासृजन् इदम् नो हव्यम् प्रदापयेति सोऽब्रवीत्वरम् वृणै दशभारात्रे जातम् न दोहन् आसङ्गमम् भात्रा सहचराणीति तस्माद्वत्सम् जातम् दशरात्रेन्न दुहन्ति आसङ्गमम् भात्रा सहचरति वाने वृतग्रह्यस्य तस्माद्वत्सकम् सकम् सृष्टधयकम् रुद्रो घातुकः अतिः सन्धान्धयति। वसूनान्ताधीतेन रुद्राणामूर्म्या आदित्यानाम् तेजसा विश्वेषाम् देवानाम् क्रतुना मरुतामेन्मजुहोमि स्वाहा अभिभूतिरहमागमम् इन्द्रसखा स्वायुधः आस्वाशासु दुष्टः इदम् वच्चो अग्निना दत्तमागात् यशो भर्गः सह ओजो बलम् च दीर्घायुक्ताय शतशारदाय प्रतिगृह्णामि महते वीर्याय आयुरसि विश्वायुरसि सर्वायुरसि सर्वमायुरसि सर्वम् म आयुर्भूयात् सर्वमायुर्गेशम् भूर्भुवः सुवः अग्निर्धर्मेणाम् नादः मृत्युर्धर्मेणाम् नपतिः ब्रह्मक्षत्रज्ञ स्वाहा प्रजापतिः प्रणेता बृहस्पतिः पुरजेता यमः पन्थाः चन्द्रमाः पुनरसु स्वाहा अग्निरन्नादोऽन्नपतिः अन्नाद्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा सोमो राजा राजपतिः राज्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा वरुणः सम्राट् सम्राट्पतिः साम्राज्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा। मित्रः क्षत्रम् क्षत्रपतिः क्षत्रमस्मिन् यज्ञे यजमानाय ददातु स्वाहा। इन्द्रो बलम् बलपतिः बलमस्मिन् यज्ञे यजमानाय ददातु स्वाहा। बृहस्पतिर्ब्रह्म ब्रह्मपतिः ब्रह्मास्मिन् यज्ञे यजमानाय ददातु स्वाहा। सविता राष्ट्रगं राष्ट्रपतिः राष्ट्रमस्मिन् यज्ञे यजमानाय ददातु स्वाहा। पूषा विशां विट्पतिः विषमस्मिन् यज्ञे यजमानाय ददातु स्वाहा। सरस्वती पुष्टिः पुष्टिपत्नी पुष्टिमस्मिन् यज्ञे यजमानाय ददातु स्वाहा। प्रष्टापसूनां मिथुनानागं रोपकृद्रोपपतिः रूपेणास्मिन् यज्ञे यजमानाय पशून् ददातु स्वाहा। आ ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसे जायतामित्याह। ब्राह्मण एव ब्रह्मवर्चसं दधाति। तस्मात् पुरा ब्राह्मणो ब्रह्मवर्चस्य जायत। आस्मिन् राष्ट्रे राजन्यनि सद्यश्चूरो महारथो जायतामित्याह। राजन्यदेव शौर्यं महिमानं दधाति। तस्मात् पुरा राजन्यनि सद्यश्चूरो महारथो जायत। दोग्ध्रीधेनुरित्याह। धेन्वामेव पयो दधाति। तस्मात् पुरा दोग्ध्रीधेनुरजायत। वोढा नड्वानित्याह। अनडुह्येव वीर्यं दधाति। तस्मात् पुरा वोढा नड्वा न जायत। आशुः सप्तिरित्याह। अश्व एव जवं दधाति। तस्मात् पुराशुरश्वो जायत। पुरन्धिर्योषेत्याह। योषित्येव रूपं दधाति। तस्मात् स्त्री युवतिः प्रिया भावुका जिष्णोरथेष्ठा इत्याह। आह वै तत्र जिष्णोरथेष्ठा जायते। यत्रैतेन यज्ञेन यजन्ते सभेयो जुवेत्याह। यो वै पूर्ववयसि स सभेयो युवा। तस्माद्युवा पुमान् प्रियो भावुकः। आस्य यजमानस्य वेदो जायतामित्याह। आह वै तत्र यजमानस्य वेदो जायते। यत्रैतेन यज्ञेन यजन्ते निकामे निकामेन पर्जन्यो वर्षत्वित्याह। निकामे निकामे हवै तत्र पर्जन्यो वर्षति। यत्रैतेन यज्ञेन यजन्ते फलिन्यो न ओषधयः पच्यन्तामित्याह। फलिन्यो हवै तत्रौषधयः पच्यन्ते। यत्रैतेन यज्ञेन यजन्ते योगक्षेमो नः कल्पतामित्याह। कल्पते हवै तत्र प्रजाभ्यो योगक्षेमः। यत्रैतेन यज्ञेन यजन्ते एतेन वारमनवारमेत एतेन वारमपारमपारमनवारमेत एतेन वारमपारम् अनवारमपारमपारमपारमनवारमनवारमपारम् प्रप्रापारमनवारमनवारमपारम् प्रा अपारम् प्रप्रापारमपारम् प्रप्लवन्ते प्लवन्ते प्रापारमपारम् प्रप्लवन्ते प्रप्लवन्ते प्लवन्ते प्रप्रप्लवन्ते ये प्लवन्ते प्रप्रप्लवन्ते ये। प्लवन्ते ते प्लवन्ते प्लवन्ते ते संवत्सरगुं संवत्सरं ये प्लवन्ते प्लवन्ते ते संवत्सरम् ये संवत्सरगुं संवत्सरं ये संवत्सरमुपयन्त्युपयन्ति संवत्सरं ये संवत्सरमुपयन्ति संवत्सरमुपयन्त्युपयन्ति संवत्सरगुं संवत्सरमुपयन्ति यद्यदुपयन्ति संवत्सरगुं संवत्सरमुपयन्ति यत् संवत्सरमिति संवत्सरम् उपयन्ति यद्यदुपयन्त्युपयन्ति यद्बृहद्रथन्तरे बृहद्रथन्तरे यदुपयन्त्युपयन्ति यद्बृहद्रथन्तरे उपयन्तीत्युपयन्ति यद्बृहद्रथन्तरे बृहद्रथन्तरे यद्यद्बृहद्रथन्तरे अन्वत्येयुरन्वत्येयुर्बृहद्रथन्तरे यद्यद्बृहद्रथन्तरे अन्वत्येयुः बृहद्रथन्तरे अन्वत्येयुरन्वत्येयुर्बृहद्रथन्तरे बृहद्रथन्तरे अन्वत्येयुर्यथा यथान्वत्येयुर्बृहद्रथन्तरे बृहद्रथन्तरे अन्वत्येयुर्यथा बृहद्रथन्तरे इति बृहत् रथन्तरे अन्वत्येयुर्यथा यथान्वत्येयुरन्वत्येयुर्यथा मध्ये मध्ये यथान्वत्येयुरन्वत्येयुर्यथा मध्ये अन्वत्येयुरित्यनु अर्जेयुः यथा मध्ये मध्ये यथा यथा मध्ये सपुत्रस्य मध्ये यथा यथा मध्ये सपुत्रस्य मध्ये सपुत्रस्य मध्ये मध्ये सपुत्रस्य प्लवम् प्लवम् सपुत्रस्य मध्ये मध्ये सपुत्रस्य प्लवम् सपुत्रस्य प्लवम् प्लवगुं सपुत्रस्य प्लवमन्वत्येयुरन्वत्येयुः प्लवगुं सपुत्रस्य प्लवमन्वत्येयुः प्लवमन्वत्येयुरन्वत्येयुः प्लवम् प्लवमन्वत्येयुस्तादृक्तादृगन्वत्येयुः प्लवम् प्लवमन्वत्येयुस्तादृक् अन्वत्येयुस्तादृक्तादृगन्वत्येयुरन्वत्येयुस्तादृक्तत्तत्तादृगन्वत्येयुरन्वत्येयुस्तादृक्तत् अन्वत्येयुरित्यनु अर्जेयुः तादृक्तत्तत्तादृक्तादृक्तदनुत्सर्गमनुत्सर्गम् तत्तादृक्तादृक्तदनुत्सर्गम् तदनुत्सर्गमनुत्सर्गम् तत्तदनुत्सर्गम् बृहद्रथन्तराभ्याम् बृहद्रथन्तराभ्यामनुत्सर्गम् तत्तदनुत्सर्गम् बृहद्रथन्तराभ्याम् अनुत्सर्गम् बृहद्रथन्तराभ्याम् बृहद्रथन्तराभ्यामनुत्सर्गमनुत्सर्गम् बृहद्रथन्तराभ्यामित्वेत्ता बृहद्रथन्तराभ्यामनुत्सर्गमनुत्सर्गम् बृहद्रथन्तराभ्यामित्वा अनुत्सर्गमित्यनुत् सर्गम् बृहद्रथन्तराभ्यामित्वेत्ता बृहद्रथन्तराभ्याम् बृहद्रथन्तराभ्यामित्वा प्रतिष्ठाम् प्रतिष्ठामित्वा बृहद्रथन्तराभ्याम् बृहद्रथन्तराभ्यामित्वा प्रतिष्ठाम् बृहद्रथन्तराभ्यामिति बृहद् रथन्तराभ्याम् हित्वा प्रतिष्ठाम् प्रतिष्ठामित्वेत्ता प्रतिष्ठाम् गच्छन्ति गच्छन्ति प्रतिष्ठामित्वेत्ता प्रतिष्ठाम् गच्छन्ति प्रतिष्ठाम् गच्छन्ति गच्छन्ति प्रतिष्ठाम् प्रतिष्ठाम् गच्छन्ति सर्वेभ्यः सर्वेभ्यो गच्छन्ति प्रतिष्ठाम् प्रतिष्ठाम् गच्छन्ति सर्वेभ्यः प्रतिष्ठामिति प्रतिष्ठाम् गच्छन्ति सर्वेभ्यः सर्वेभ्यो गच्छन्ति गच्छन्ति सर्वेभ्यो वै वै सर्वेभ्यो गच्छन्ति गच्छन्ति सर्वेभ्यो वै सर्वेभ्यो वै वै सर्वेभ्यः सर्वेभ्यो वै कामेभ्यः कामेभ्यो वै सर्वेभ्यः सर्वेभ्यो वै कामेभ्यः वै कामेभ्यः कामेभ्यो वै वै कामेभ्यः सन्धिः सन्धिः कामेभ्यो वै वै कामेभ्यः सन्धिः कामेभ्यः सन्धिः सन्धिः कामेभ्यः कामेभ्यः सन्धिः। दद्धिः दुहे तत्तद्दुहे दुहे तद्यजमाना यजमानास्तद्दुहे दुहे तद्यजमानाः तद्यजमाना यजमानास्तत्तद्यजमानाः सर्वान् सर्वान् यजमानास्तत्तद्यजमानाः सर्वान् यजमानाः सर्वान् सर्वान् यजमाना यजमानाः सर्वान् कामान् कामान् सर्वान् यजमाना यजमानाः सर्वान् कामान् सर्वान् कामान् कामान् सर्वान् सर्वान् कामानवाप कामान् सर्वान् सर्वान् कामानवा कामानवापकामान् कामानवरुन्धते रुन्धते वकामान् कामानवरुन्धते अवरुन्धते रुन्धते वावरुन्धते रुन्धत इति रुन्धते। पवयति चित्पतिश्चित्पतिः पवयति पवयति चित्पतिस्त्वा त्वा चित्पतिः पवयति पवयति चित्पतिस्त्वा चित्पतिस्त्वा त्वा चित्पतिश्चित्पतिस्त्वा पुनातु पुनातु त्वा चित्पतिश्चित्पतिस्त्वा पुनातु चित्पतिरिति चित्पतिः त्वा पुनातु पुनातु त्वा त्वा पुनात्वितीति पुनातु त्वा त्वा पुनात्विति पुनात्वितेति पुनातु पुनात्वित्याहाहेति पुनातु पुनात्वित्याह इत्याहाहेतीत्याह मनो मन आहेतीत्याह मनः आह मनो मन आहाह मनो वै वै मन आहाह मनो वै वै मनो मनो वै चित्पतिश्चित्पतिर्वै मनो मनो वै चित्पतिः वै चित्पतिश्चित्पतिर्वै वै चित्पतिर्मनसा मनसा चित्पतिर्वै वै चित्पतिर्मनसा चित्पतिर्मनसा मनसा चित्पतिश्चित्पतिर्मनसैवैव मनसा चित्पतिश्चित्पतिर्मनसैव चित्पतिरिति चित्पतिः मनसैवैव मनसा मनसैवैनमेनमेव मनसा मनसैवैनम् एवैनमेनमेवैवैनं पवयति पवयत्येनमेवैवैनं पवयति एनं पवयति पवयत्येनमेनं पवयति वाक्पतिर्वाक्पतिः पवयत्येनमेनं पवयति वाक्पतिः पवयति वाक्पतिर्वाक्पतिः पवयति पवयति वाक्पतिस्त्वा त्वा वाक्पतिः पवयति पवयति वाक्पतिस्त्वा वाक्पतिस्त्वा त्वा वाक्पतिर्वाक्पतिस्त्वा पुनातु पुनातु त्वा वाक्पतिर्वाक्पतिस्त्वा पुनातु वाक्पतिरिति वाक्पतिः त्वा पुनातु पुनातु त्वा त्वा पुनात्वितीति पुनातु त्वा त्वा पुनात्विति पुनात्वितीति पुनातु पुनात्वित्याहाहेति पुनातु पुनात्वित्याह इत्याहाहेतीत्याह वाचा वाचा हेतीत्याह वाचा आह वाचा वाचाहाह वाचैवैव वाचाहाह वाचैव वाचैवैव वाचा वाचैवैनमेनमेव वाचा वाचैवैनम् एवैनमेनमेवैवैनं पवयति पवयत्येनमेवैवैनं पवयति एनं पवयति पवयत्येनमेनं पवयति देवो देवः पवयत्येनमेनं पवयति देवः पवयति देवो देवः पवयति पवयति देवस्त्वा त्वा देवः पवयति पवयति देवस्त्वा देवस्त्वा त्वा देवो देवस्त्वा सविता सविता त्वा देवो देवस्त्वा सविता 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 त्वा त्वा सविता पुनातु पुनातु सविता त्वा त्वा सविता पुनातु सविता पुनातु पुनातु सविता सविता पुनात्वितीति पुनातु सविता सविता पुनात्विति पुनात्वितीति पुनातु पुनात्वित्याहाहेति पुनातु पुनात्वित्याह इत्याहाहेतीत्याह सवितृप्रसूतः सवितृप्रसूत आहेतीत्याह सवितृप्रसूतः। आह सवितृप्रसूतः सवितृप्रसूत आहाह सवितृप्रसूत एवैव सवितृप्रसूताः सवितृप्रसूत एव सवितृप्रसूत एवैव सवितृप्रसूतः सवितृप्रसूत एवैनमेनमेव सवितृप्रसूतः सवितृप्रसूत एवैनम् सवितृप्रसूत इति सवितृप्रसूतः एवैनमेनमेवैवैनं पवयति पवयत्येनमेवैवैनं पवयति एनं पवयति पवयत्येनमेनं पवयति तस्य तस्य पवयत्येनमेनं पवयति तस्य तस्य पवयति पवयति तस्य ते तस्य पवयति पवयति तस्य ते तस्य ते पवित्रपते पवित्रपते ते तस्य ते पवित्रपते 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 ते पवित्रपते पवित्रेण पवित्रेण पवित्रपते ते पवित्रपते पवित्रेण पवित्रपते पवित्रेण पवित्रेण पवित्रपते पवित्रपते पवित्रेण यस्मै यस्मै पवित्रेण पवित्रपते पवित्रपते पवित्रेण यस्मै पवित्रपत इति पवित्रपते पवित्रेण यस्मै यस्मै पवित्रेण पवित्रेण यस्मै कङ्कं यस्मै पवित्रेण पवित्रेण यस्मै कम् यस्मै कङ्कं यस्मै यस्मै कं पुने पुने कं यस्मै यस्मै कं पुने पुने कं कं पुने तत्तत् पुने कं कं पुने तत् पुने तत्तत् पुने पुने तच्छकेजकं शकेयं तत् पुने पुने तच्छकेयम् तच्छकेजकं शकेयं तत्तच्छकेयमितीति शकेयं तत्तच्छकेयमिति शकेयमितीति शकेजकं शकेयमित्याहाहेति शकेजकं शकेयमित्याह इत्याहाहेतीत्याहाशिषमाशिषमाहेतीत्याहाशिषम् आहाशिषमाशिषमाहाहाशिषमेवैवाशिषमाहाहाशिषमेव आशिषमित्याशिषम् एवैतामेतामेवैवैतामेतामेवैवैतामा एतामैतामेतामाशास्ते शास्त ऐतामेतामाशास्ते आशास्ते शास्त आशास्ते शास्त इति शास्ते। यो वा अश्वस्य मेध्यस्य लोभनिवेद अश्वस्यैव मेध्यस्य लोभं लोभं जुहोति अहोरात्रे वा अश्वस्य मेध्यस्य लोमनि यत्सायं प्रातर्जुहोति अश्वस्यैव मेध्यस्य लोभं लोभं जुहोति। एतदनुकृति हस्म वै पुरा अश्वस्य मेध्यस्य लोमं लोमं जुह्वति। यो वा अश्वस्य मेध्यस्य पदे वेद अश्वस्यैव मेध्यस्य पदे पदे जुहोति। दर्शपूर्णमासौ वा अश्वस्य मेध्यस्य पदे यद्दर्शपूर्णमासौ यजते अश्वस्यैव मेध्यस्य पदे पदे जुहोति। एतदनुकृति हस्म वै पुरा अश्वस्य मेध्यस्य पदे पदे जुह्वति। यो वा अश्वस्य मेध्यस्य विवर्तनं वेद अश्वस्यैव मेध्यस्य विवर्तने विवर्तने जुहोति। असौ वा आदित्योऽश्वः स आहवनीयमागच्छति तद्विवर्तते। यदग्निहोत्रं जुहोति अश्वस्यैव मेध्यस्य विवर्तने विवर्तने जुहोति। एतदनुकृति हस्म वै पुरा अश्वस्य मेध्यस्य विवर्तने विवर्तने जुह्वति। साङ्ग्रहण्येष्ट्यायजते इमां जनतागुं सङ्गृह्णानीति। द्वादशारत्नीरशना भवति। द्वादशमासाः संवत्सरः। संवत्सरमेवावरुन्धे। मौञ्जी भवति। ऊर्ध्वै मुञ्जाः। ऊर्जमेवावरुन्धे। चित्रानक्षत्रम् भवति। चित्रम् वा एतत्कर्म यदश्वमेधस्य वृद्ध्यै। पुण्यनामदे भजनमध्यपश्यति। पुण्यमेव तेन कीर्तिमभिजयति। ओ।